महीपते सौभद्रश्च महाबाहो शङ्खं दध्मो पृथक् पृथक् साघोषो धात्रराष्ट्राणां हृदयानि व्यदारयन् नभश्च पृथिवीं चैव कोमोलोभ्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धात्रराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यमिदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयामेच्युत यावदेतानिरीक्षेऽहं दद्युकामानवस्थितान् वैमया सह योद्धव्यमस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं या एतेन्द्र समागताः धात्रराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकित्सकः सञ्जय उवाच एवमुक्त्वा